శ్రీ గురుభ్యో నమ వ్యాస విరచిత శ్రీమద్భాగవతంలో దశమ స్కందంలో నేడు మనం నలభై ఎనిమిదవ అధ్యాయం శ్లోకపారాయణ అభ్యాసాన్ని మనం చేసుకుందాం ఈ అధ్యాయంలో వ్యాసుల వారు విశేషమైనటువంటి ఒక కృష్ణలీలని కృష్ణ భక్తులలో వ్యత్యాసాన్ని చూపించారు అందులో త్రివక్ర అనేటువంటి పేరుతో వచ్చినటువంటి కుబ్జ మధురలో ప్రవేశించినటువంటి బలరామకృష్ణులు ఇద్దరికీ కూడా చక్కటి గంధమాల్యాదుల్ని సుగంధ భరితమైనటువంటి గంధాన్ని చందనాదుల్ని ఇవ్వటం వలన స్వామివారు ఆ కుబ్జను అనుగ్రహించడం జరిగింది ఆమె ఇంటికి కంసవధ అనంతరం వస్తానని చెప్పారు స్వామి అలాగే కంసుడి వధ అనంతరం కుబ్జని అనుగ్రహించడం జరిగింది ఆ గృహంలో గృహానికి వెళ్ళి ఆమె గృహానికి అయితే ఆ కుబ్జ స్వామివారితో రమించింది ఆ తర్వాత స్వామివారిని ఏమని కోరుకున్నది అనేటువంటిది ఒక విధానమైనటువంటి భక్తిని వర్ణించారు రెండో విధమైనటువంటి భక్తి అక్రూరుడి విధానంలో వర్ణించారు స్వామివారు అక్కడి నుంచి కృష్ణ పరమాత్ముడు అక్రూరుడి నివాసానికి వెళ్ళడం జరుగుతుంది అక్రూరుడు చక్కగా అతిథి మర్యాదలు చేసి స్వామివారికి పాదసేవ చేస్తూ ఆయనని రింపజేసుకుంటూ చివరికి ఈ సంసార భావబంధాల నుంచి విముక్తిని కలిగించమని చెప్పి వేడుకున్నాడు అక్రూరు అక్కడేమన్నా ఆమె ఏమన్నా ఈ సంసార భావబంధాల నుంచి విముక్తిని కోరుకోకుండా ఇంకొన్నాళ్ళు ఈ విధమైనటువంటి శారీరక సుఖాన్ని కోరుకున్నది పుజ ఇంకో మూడు రోజులు ఉండ ఉండమని చెప్పి వేడుకున్నది ఇక్కడేమన్నా అక్రూరుడు ఏమన్నా ఈ బంధనాల నుంచి విముక్తిని కోరుకుంటూ చక్కగా మోక్షాన్ని ప్రసాదించమని వేడుకున్నాడు అక్రూరు అట్లా ఇద్దరు భక్తుల మధ్యలో ఉన్నటువంటి వ్యత్యాసము ఆ భక్తిలో ఉన్నటువంటి వ్యత్యాసాన్ని రాసుల వారు ఈ అధ్యాయంలో వివరించడం జరిగింది శ్లోక పారాయణ చేసుకునే ముందు ముందుగా భగవన్నామ సంకీర్తన చేసుకుని ఒక్కొక్కరు పది పది శ్లోకాలు చొప్పున మనం నేను ప్రారంభించుకున్నా కామేశ్వరి గారితో ప్రారంభిద్దాం ముందుగా భగవన్నామరధరం విష్ణుం శశివర్ణం చతుర్భుజం प्रसन्नवदनं ध्यायेत्सर्वविघ्नोपशान्तये यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं परासरात्मजं वन्दे सुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः नारायणं नमस्कृत्य नरं चैव नरोत्तमम् దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్ హరి కామిశ్రి గారు నమస్కారం గురుగారు నలభై ఎనిమిదవ అధ్యాయము శ్రీకృష్ణుడు కుబ్జగృహములకు अक्रूरुण्टिकिनि वेळुट श्रीसुक उवाच अध भगवान् सर्वात्मा सर्वदर्शनः स्थैरन्ध्र्या कामतप्तायाः प्रियमिच्छन् गृहं ययौ महोर्होपस्करैराक्ष्यं कामोपायोपबृंहितम् धूपैः सुरभिधूः स ग्रन्थैरपि गुरु, मण्डितम् गृहं तमायान्तमवेक्ष सासनात् सज्जः समुत्थाय हि सभाजयाम् यद्धोपसङ्गम्यसखिभिरच्युतं सभाजयामासत् तथोद्धव साधुतया विपूजितो न शीतदुर्व्याम् अभिमृष्य चासनाम् कृष्णोऽपि तूर्णं शयनं महाधनं विवेकलोकाचरितां जनुव्रतः सामज्यकाले पदुकूलभूषण सक्रन्थताम्बूल सा सुधासवादिभिः प्रसाधितात्मोपसारमाधवम् ्रीड लीलोत्स्मितविभ्रमेक्षितैः आहूय कान्तां नवसङ्गमक्रियां विशङ्कितां कङ्कणभूषिते करे प्रकृह्यसय्याम् अधिवेश्य रामयां

अक्रूरभवनं कृष्टः सह रामोत्त प्रभुः किञ्चित् चिकीर्षयन् प्रागा अक्रूरप्रियकाम्यया सतावीक्षस्वभान्धना स्वबान्धवान् प्रत्युत्थाय प्रमुदितः परिष्पज्याभ्यनन्दत न नाम कृष्टं रामं च सतेर् अप्यभिवादितः पूजय मास विधिवत् हुता सन् परिग्रहान् पादावने जी राभो कारयन् शिरसा नृपा अह्निनाम्बरै दिव्यैः गन्धस्रग्भूषणोत्तमैः अर्चित्वा शिरसा नम्या पादामङ्कगतौ मुजन् प्रस्य प्रस्ययामनतो क्रूरः पृष्टरामावभाषत दिश्या पापो हतं कंसः सानुगो वामिदं कुलम् भवद्भ्याम् उदुतं कृच्छा दुरन्ताश्च समेधितम् युवां प्रधानपुरुषौ जगद्धेतु जगन्मयौ भवद्भ्यान्न विना किञ्चित् परमस्ति न चापरम्

వాసంతిగారు చదవాలి లక్ష్మి గారు మీరు చదవండి మీ తర్వాత రంగనాథ్ గారు చదువుతారు చదవండి అమ్మాధ్ గారు सुसस्यथो लुम्पसि पाशि विश्वं रजस्तमसत्त्वगुणैः स्वशक्तिभिः न बध्यसे तद्गुणकर्मभिर्वा ज्ञानात्मनस्ते क्वच बन्धयेतुः देहाद्युपाधेरनिरूपितत्वात् भवो न साक्षान्नभिदात्मनः अतो न बन्धस्तव मोक्षः स्यातां निकामस्त्वयि नो विवेकः त्वयोदितोऽयं जगतो हिताय यदा यदा वेदपथः पुराणः बाध्येतपाषन्नपथैरसद्भिः तदा भवन् सत्वगुणं विभर्ति सत्वं प्रभोज्य वसुदेवगृहे अवतीर्णः स्वांशेन भारमपनेतुमिहासि भूमेः क्षौहिनीशतवधेन सुरेतरांश राज्ञामुष्य च कुलस्य यशो वितन्वन् अद्य शनो वसत यः खलु भूरिभागाः यः सर्वदेव मूर्तिः यत्पादशौच सलिलं त्रिजगत् त्रिजगत् पुनः

आत्मानमप्युपचयापचयौ न यस्य निश्च भवानि भवानिहनः प्रतीतो योगेश्वरैरपि दुरापद्धतिः सुरेशैः छिन्द्वाशुन छिन्धाशुनश्रुतकलत्र धनाप्तगेहा देहादिमोहरशनं रशनां भवदीयमायाम् उवाच ఇచిటితాసంసదస్చా భకేన భాగవాన భరివ అపృరం స్రాస్వితమ్ప్రాహా గిర్భిస్మో థిర్నా నివార్త్త్ ప్రలా గర్రం తమ్రలా న్న్నా క్రలా श्लाघ्यो बन्धुश्च नित्य वयं तु रक्ष्या पोष्याश्च अनुकम्प्याः प्रजाहि भवद्विधा महाभागा निषेव्या अर्हसत्तमाः श्रेयस्कामैर्निभिर्नित्यं देवास्वार्था न साधवः सह्यं, सह्यं मा,

स भवान् सुहृदां वैनः श्रेयान् श्रेयश्चिकीर्षया जिज्ञासार्थं पाण्डवानां गच्छस्वत्वं गजाह्वयम् पितर्युपरते बालाः सह मात्रा सुदुःखिताः आनीता स्वपुरं राज्ञा वसन्त इति शुश्रुमः शुश्रुमा लोकेषु राजाम्बिका दीनधी भ्रातृपुत्रेषु वर्तते नूनं दुष् दुष्पुत्र वशगोऽन्धधृक् गच्छ जानाहि तद्वृत्ता मधुना साद, साध् यथा यथाशं सुहृदां भवेत् इच्छक्रोरम समादिष्या भगवान हरिरीश्वरः ऋष्वरहा संकर्षनोद्ध संकर्षनोद्धां सर्षम संकर्षनोद्ध वाद्याम वहीं तथा स्वाभावनं दाने बढ़ते हैं संकर्षना उद्धवाप्यं इधर संकर्षनोद्धाप्यं आवाहन होगा तुम्हारी चलता है इत्यक्रूरं समादिश्य भगवान् हरिरेश्वरः स्वभवनं श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्दे पूर्वार्थे अष्टाचत्वारिंशोऽध्यायः నేను నే శ్రీకృష్ణుడు కుబ్జగృహమునకును అక్రూరిని శ్రీ వెల్లుట శ్రీశుక అధ విఘ్నాయ భగవాన్ సర్వాత్మా సర్వదర్శన సైరంద్ర కామత ప్రియమిన్ గృహం महार्होपस्करैराढ्यां कामो मुक्तादाम मुक् मुक्तादामपताकाभिर्वितानशयनासनैः धूपैः सुरभिर्भिर्दी दीपैः स्रग् सग् स्रग्गन्धैरपि मण्डितं गृहं तमायान्तमवेक्षसासनात् सद्यः समुत्थाय खिजातसम्भ्रमा यथोपसंगम्य सखीभिरक्ष्युतं सभाजयामास सदासनादिभिः तथोद्धवः तद, तद, साधु तयाभिपूजितो दुर्व्यामभि नषीदुर्व्यामभिमृष्यचासनं कृष्णोऽपि तूर्णं शयनं महाधनं

प्रग्रुष्यशैया मधिवेश्यरामया रेमेनु लेपार पनपून्पुन्यलेशया सानंग तप्त कुच योरु रसस्त धाप्ष्णोह जिग्रंत जिग्रंत्यनंत चरनेन रुजो मृझंती दोर्भ्याम्स्तनां तरगतं परिरभ्यकांतं आनन्द मूर्ति मजहादत सैवं, सैवं कैवल्यनाथं तं प्राप्य दुष्प्रापमीश्वरम् अङ्गरागार्पणे नाहो दुर्भगेद गेद च अखोशतामिह अघोषतामिह प्रेष्ट दिनानि कति चिन्मयां रमस्वनोत्सहे त्यक्तुं सङ्गं तेऽम्बुरुभेक्षणा कामवरं दत्वा मानयित्वा च मानदः

সা no, না <laughs> <laughs>

स्यातां निकामस्त्वयिनो विवेकः त्वयोदितोऽयं जगतो हिताय यदा यदा वेदपथः पुराणः बाध्येतपाषण्डपथैरसद्भिः तदा भवान् सत्त्वगुणं बिभर्ति सत्त्वं प्रबोध्य वसुदेव गृहेऽवतीर्णः स्वांशेन भारमपनेतुमिहासि भूमेः अक्षोभिनिंशतवधेन राज्याम ममुष्के चक्कुलस क्या यह तो वितन बन्ना अध्येशनों खलु भूरि भागा हा यत्सर्व देव पित्र भूता यत्पादशोच तलिलं दिगदतुनातिं तत्रम दिगद गुरु रथोक्षजा या याव प्रविष्टा हा तो पंडितस्वदपरमुशरणं समियाद क्तप्रियाद्रुतगिर सुहृद कृतज्ञाते सर्वांददाति सुहृदो भजतो भिकामान् आत्मा नमप्युवच आत्मा नमप्युपचया पचयोनयस्य जनार्दन बव नेहन प्रतिंतो योगेश्वर तिरपिदुरा पग तुरा पगति सुरेशैहि सिन्ध्याशुन